अथ श्रीस्वयंवरा पार्वती मंत्रमाला स्तोत्रम् ध्यानम् शम्भुं जगन्मोहनरूपपूर्णं विलोक्य लज्जाकुलितां स्मिताढ्यां मधुकमालां स्वसखीकराभ्यां संबिभ्रतीमाद्रिसुतां भजेयम् हेमाभां मतिवागतीतगुणशीलान्तामशिल्पाकृतिं प्रेमारोहमनोहरां करलसत्कल्याणदामान्वितां श्यामामीश्वरमुद्यतां वरयितुं त्रैलोक्यसम्मोहिनीं कामापादनकल्पवल्लिमनिशं वन्दे परां देवताम् बालार्कायुतसुप्रभां करतले रोलम्बमालाकुलां मालां सन्दधतीं मनोहरतनुं मन्दस्मितोद्यन्मुखीं मन्दं मन्दमुपेयुषीं वरयितुं शम्भुं जगन्मोहिनीम् वन्दे देवमुनीन्द्रवन्दितपदाम् इष्टार्थदां पार्वतीम् करधृतवर्णमाल्या सर्वरत्नाङ्गभूषा निखिलनयनचेतो हारिरूपाग्र्यवेषा भवतु भवदभीष्टप्राप्त्यै शैलकन्या पुरुषयुवतिवश्या कृष्टिनित्यप्रहर्षा। अथ स्तोत्रम् बन्धूकवर्णामरुणां सुगात्रां शम्भुं समुद्दिश्य शणैरुपेताम् अम्भोजमृद्वीमभिलाषदात्रीं सम्भावये निर्जरदारुकल्पाम् ह्रीं मन्तराणि चरणाग्रगतिप्रपातेषु आमञ्जुसङ्क्वणितकङ्कणकिङ्किणीनि कामं कुमारि तव तानि शिवे स्मरामि क्षेमङ्कराणि जनकालयखेलनानि योगेन बाल्यवयसो ललितां पुरस्तात् द्रागेव कण्ठविलसत्कनकोर्मिकौघाम् आकम्रनद्धरषणां भवतीं निरीक्षे श्रीकण्ठभामिनी कदा प्रपदीनवेणीं गिर्यल्पमुग्धविशदं नवयौवनं श्रीधुर्यं विलासमयमक्षिणकृशं विलग्ने पर्युच्छ्रितं कुचभरे जगने घनं यत् पर्युत्सुकोऽस्मि सततं जननी प्रसीद निर्धूतकुण्डलमुदञ्चितघर्मलेशं विस्रस्तकेशमभितश्चलदीक्षणान्तम् निर्ध्वानि कङ्कणमुदग्रकुचान्तमन्तः बध्नामि तात गृहकन्दुकखेलनं ते योगीश्वरं प्रचुरभक्तिगिरीशमारात् एकान्तवर्तिनमुपेत्य तपश्चरन्तम् आकाङ्क्षया परिचरेष्णुमनाकुलां त्वाम् ये केचिदीश्वर भजन्ति त एव धन्याः गिर्यात्मजे मदनदाहमहावमान पर्याकुलापुरहरे हृदयं निधाय कुर्यास्तपो विदधति कुशलानि भूभृत् पर्यायपीनकुचकुम्भविशुम्भदङ्गी निध्यायमानसदृशा मुहुरिन्दुचूडम् मध्ये स्थिता रहसि पञ्चहुताशनानां तत्तादृशेन तपसा जगदण्डभाजां वित्रा सदा त्रिपरिपाहि सदा शिवे नः योग्यं वटोर्वपुरुपस्थितमात्मभक्तिं
दीर्घां परीक्षितुमनुक्षणमाक्षिपन्तम् साक्षाद्गिरीशमवधूय रुषा प्रयाते द्रातेन संश्रितपदां भवतीं भजामः गेहे निजे वर्णदामलसत्कराब्जां व्याहारिणो पुरमुदञ्चितमन्दहासां निहारुभानुधरमुञ्चलितां वरीतुं मोहावहां त्रिभुवनस्य भजामहे त्वाम् श्वस्ता हि कङ्कणविलोकनभीतभीतं प्रत्यग्ररागविवशं मम तं निधेहि उत्स्वेदवेपथुपिनाकभृता गृहीतं रुद्राणि दक्षिणकराम्बुजमुत्तमाङ्गे रिष्टापहं भवतु भर्तृनखेन्दुबिम्ब स्पष्टानुबिम्बिततनुं विबुधापगां तां दृष्ट्वाशुरागरभसोदयाशोणकोणं दृष्टिद्वयं तव करग्रहणे स्थितं नः योगेन वे तव भवानि शिवानि दद्यात् द्रागेव सत्वरमपत्रपयानिवृत्तं साकम्पमालिवचनैर्विहिताभिमुख्यं द्रागुत्स्मितं पुरभिदा परिरब्धमङ्गम् गत्यानितम्भरमन्थरया सलज्जैः हर्थे क्षणैरसकलाक्षरवाग्विलासैः हृद्यैश्च विभ्रमगुणैर्मदनारिधैर्य प्रस्ताहारिणि शिवे जननी प्रसीद भद्रामुखेन्दुनमनादभिवीक्षणेषु प्रत्युक्तिदानविरमान्नवसत्कथासु उद्वेपनादपि हठात् परिरम्भनेषु पत्युः प्रमोदजननी जननी प्रसीद यं नाथमादिमुनयो निगमोक्तिगुम्भेषु आलक्ष्यतान्तमनसो विमुखी भवन्ति सन्नह्यतेन दयितेन मनोजविद्या नन्दानुभूतिरसिके जननी प्रसीद कल्याणकुन्तलभरं नवकल्पवल्ली पुष्पोल्लसद्बहुलसौरभलोभनीयं कल्याणदाम शशिखण्डमखण्डशोभा कल्लोलितं तव महेश्वरि संश्रयामः रिञ्चोलिका तव शिवे निटिलालकानां न्यञ्चत्पटीरतिलके निटिले विभान्ति मञ्जुप्रसन्नमुखपद्मविहारि लक्ष्मी पिञ्चातपत्ररुचिरा हृदि नः समिन्धाम् सम्यग्भ्रुवौ तव विलासभुवौ स्मरामः समुग्धमन्मथशरासनचारुरूपे हृन्मध्यगूढनिहितं हरधैर्यलक्ष्यं यन्मूलयन्त्रितकटाक्षशरैर्विभिन्नम् कम्रासितासितरुचा श्रवणान्तदीर्घाः बिम्भोकडम्भरभृतो निभृतानुकम्पाः सम्पातु कामहि भवन्तु पिनाकिवक्त्र बिम्बाभुजन्ममधुपाः सति ते कटाक्षाः लग्नाभिराममृगनाभिविचित्रपत्रं मग्नं प्रभासुमुदये तव गण्डबिम्बं चित्ते विभातु सततं मणिकुण्डलोद्यत् रत्नानुबिम्बपरिचुम्बितमम्बिके नः स्थानोः सदा भगवतः प्रियतानिधानं प्राणादपि प्रविरलस्मितलोभनीयं स्थानीकुरुष्व गिरिजे तव बन्धुजीव श्रेणीसगन्धमधरं धिषणान्तरेणः वन्दामहे कनकमङ्गलसूत्रशोभा
सन्दीप्तकुङ्कुमवलित्रयभङ्गिरम्यं मन्द्रादिक्स्वरविक्स्वरनादविद्या सन्धर्भगर्भमगजे तव कण्ठनादम् रक्षार्थमत्र मम मूर्ध्नि धत्स्व नित्यं दक्षारिगाढपरिरम्भरसानुकूलम् अक्षामहीमकटकाङ्गदरत्नशोभं लाक्षाविलं जननी पाणियुगं त्वदीयम् जम्भारिकुम्भिवरकुम्भनिभामुरोज कुम्भद्वयीं ललितसम्भृतरत्नमालाम् शम्भोर्भुजैरनुदिनं निबिडाङ्कपाली सम्भावितां भुवनसुन्दरि भावयामः गर्वापहे वटदलस्य तनूधरान्ते निर्व्यूढभासि तव नाभिसरस्य गादे शर्वावलोकरुचिमेधुररोमवल्ली निर्वासिते वसतु मे धिषणामराली मच्चेतसि स्फुरतु माररथाङ्गभङ्गीम् उच्चैर्दधानमतिपीवरतानिधानं स्वच्छन्दरत्नरशनाकलितान्तरीय प्रच्छन्नमम्ब तव कम्रनितम्बबिम्बम् स्यन्दानुरागमदवारिपुरारिचेतः सन्नागबन्धमणिवेणुकमूरुकाण्डम् बन्दीकृतेन्द्रगजपुष्करमुग्धरम्भं नन्दामसुन्दरी शिवे हृदि सन्दधानाः मुग्धोल्लसत्कनकनूपुरनग्धनाना रत्नाभयोर्ध्वगतया परितोभिरामं चित्तप्रसूतिजयकाहलकान्तिजङ्घा युग्मं त्वदीयमगनन्दिनि चिन्तयामः कट्वाङ्गपाणिमकुटेन तदा तदा सङ्गृष्टाग्रयोः प्रणतिषु प्रणयप्रकोपे अष्टाङ्गपातसहितं प्रणतोऽस्मि लब्धुम् इष्टां गतिं जननी पादपयोजयोस्ते हृद्यर्पणं मम मृजन्तु तदा त्वदङ्गम् उद्यद्रविद्युति भवेदिह सानुबिम्बम् उत्तुङ्गदैत्यसुरमौलिभिरुह्यमाना रुद्रप्रिये तव पदाब्जभावाः परागाः दद्यासुखानि मम चक्रकलान्तरस्था रक्ताम्भराभरणमाल्यधरा जपाभा रुद्राणि पाशसृणि चापशराग्रहस्ता कस्तूरिकातिलकिनी नवकुङ्कुमार्दा यत्पङ्कजन्मनिलयं करपद्मशुम्भत् अम्भोरुहं भुवनमङ्गलमाद्रियन्ते अम्भोरुहाक्षसुकृतोत्करपाकमेकं सम्भावये हृदि शिवे तव शक्तिभेदम् मन्दारकुन्दसुषमाकरपल्लवोद्यत् पुण्याक्षदामवरपुस्तकपूर्णकुम्भा चन्द्रार्धचारुमकुटा नवपद्मसंस्था सन्देदिवी तु भवती हृदि नस्त्रिनेत्रा मध्ये कदम्बवनमास्थितरत्नडोलाम् उद्यन्नखाघ्रमुखरीकृतरत्नवीणाम् अत्यन्तनीलकमनीयकलेबरां त्वाम् उत्सङ्गलालितमनोज्ञशुकीमुपासे वर्तामहे मनसि सन्धधतीं नितान्त रक्ताम्बराभयविराजिकरारविन्दाम् उद्धेलमध्यवसतिं मधुराङ्गिमायां तत्त्वात्मिकां भगवतीं भवतीं भजन्तः शम्भुप्रियां शशिकलाकलितावतंसां सम्भाविताभयवराङ्कुशपाशपाणिम्
सम्पत्प्रदाननिरतां भुवनेश्वरीं त्वां शम्भुजपारुचमपार कृपामुपासे आरूढतुङ्गतुरगां मृदुबाहुवल्लीम् आरूढपाशशृणिवेत्रलतां त्रिनेत्राम् आरोपितामखिलसन्वनने प्रगल्भाम् आराधयामि भवतीं मनसा मनोज्ञाम् कर्मात्मिके जय जयाखिलधर्ममूर्ते चिन्मात्रिके जय जय त्रिगुणस्वरूपे कल्माषघर्मपिशूनान् करुणामृताद्रैः सम्मार्जय सम्यगभिषिञ्च दृगाञ्चलैर्नः षण्णामसि त्वमधिदैवतमक्षराणां वर्णत्रयोधितमनुप्रकृतिस्त्वमेव त्वन्नाम विश्वमनुशक्तिकलं त्वदन्यत् किन्नाम दैवतमिहास्ति समस्तमूर्ते या कापि विश्वजनमोहनदिव्यमाया श्रीकामवैरिवपुरर्धहरानुभावा प्राकाश्यते जगदधीश्वरि सा त्वमस्मान् मूकाननन्यशरणान् परिपाहि दीनान् कर्त्र्यै नमोऽस्तु जगतो निखिलस्य भर्त्र्यै हर्त्र्यै नमोऽस्तु विधिविष्णुहरात्मशक्त्यै भुक्त्यै नमोऽस्तु भुवनाभिमतप्रसूत्यै मुक्त्यै नमोऽस्तु मुनिमण्डलदृश्यमूर्त्यै षड्वक्त्रहस्तिमुखजुष्टपदस्य भर्तुः इष्टोपगूहनसुधाप्लुतमानसस्य दृष्ट्या निपीयवदनेदुमदक्षिणाङ्के तुष्ट्या स्थिते वितरदेवी दयावलोकान् यत्नान्तरं भवितु भूतभवं मया यत् स्वप्नप्रजागरसुषुप्तिषु वाङ्मनोऽङ्गैः नित्यं त्वदर्चनकलासु समस्तमेतत् भक्तानुकम्पिनि ममास्तु तव प्रसादात् स्वाहेति सागरसुतेति सुरापगेति व्याहाररूपसुषमेति हरिप्रियेति निहारशैलतनयेति पृथक् प्रकाश रूपां परेशमहिषीं भवतीं भजामः हारस्फुरत्कुचगिरे हरजीवनाथे हारिस्वरूपिणि हरिप्रमुखाभिवन्द्ये हेरम्भशक्तिधरनन्दिनि हेमवर्णे हे चण्डि हैमवती देवी नमो नमस्ते ये तु स्वयंवरमहास्तवमन्त्रमेतत् प्रातर्नरा सकलसिद्धिकरं जपन्ति भूतिप्रभावजनरञ्जनकीर्तिसौन्दर्य आरोग्यमायुरपि दीर्घममीलभन्ते शतक्रतुप्रभृत्यमर्त्यतत्यभिप्रणत्युपक्रमप्रसृद्वरस्मितप्रभाञ्चिततास्य पङ्कजे हरिप्रिये वरप्रधे धराधरेन्द्रकन्यके हरिद्रया समन्विते दरिद्रतां हरधृतम् इति श्रीदुर्वासामुनिविरचित श्रीस्वयंवरा पार्वती मन्त्रमाला स्तोत्रं सम्पूर्णम्।